अथ श्रीवेङ्कटेशस्तोत्रम्। हरि ओं। वेङ्कटेशो वासुदेवः प्रद्युम्नोऽमितविक्रमः सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्णः केशवः गरुडध्वजः वराहो वामनश्चैव नारायणदोक्षजः श्रीधरः पुण्डरीकाक्षो सर्वदेवासुतो हरिः श्रीनरसिंहो महासिंहः सूत्राकारः पुरातनः रमानाथ महीभरतः भूधरः पुरुषोत्तमः चोलपुत्रः प्रियशान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियपतिः अच्युतानन्तगोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इति इदं कीर्तितमस्य विष्णोरमिततेजसः त्रिकालेय पठे नित्यं पापं तस्य न विद्यते राजोद्धारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रः निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टात् तमं लोके तत्त्वं प्राप्नोति संशयः ऐश्वर्यं राजसन्मानं भक्तिमुक्तिफलप्रदं विष्णुलोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुक्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाद्रिसमं स्थानो ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशो समो देवो न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थान् साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटगिरिमहात्म्ये श्रीवेङ्कटेशस्तोत्रं सम्पूर्णम्। श्रीकृष्णार्पणमस्तु। हरे श्रीनिवास।